वक्ष्यामशीषतः यद्दत्वा नेगपुयोन्यत् नतं ववशिष्यति मनुष्याणां शास्त्रेषु गच्छिष्यतः यततामपि सिद्धानां कज्जन्मां वेति तत्ततरा भूमिरापो नलवायो कर्मणो बुद्धिरेव च अहंकारिति यम्मे भिन्नु प्रकृतिरष्टदा अपुरेयत्मितस्तन्यं प्रकृतिं विद्धि मे परां जीवभूतं महाबाहो येदन्नार्यत जगतेत जोनीनि भूतानि सर्वाणि क्षिपताये अहं कृष्णस्तु जगतः प्रभवस्तदा मत्तः परतरं नान्यं किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं तु त्रिमणिगणाय रसोगमक्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणव सर्ववेदेषु शब्दके पौरुषं ऋषु पुण्यो गन्धप्युदिं तेजस्सासि विभावसौ बीजन्मां सर्वभूतानां विद्धि पार्थ सनातनम् बुद्धि मतापस्मि तेजस विभावसौ